Chapter 1, Sloka 26. Tatra pashyat stithan partah. Tatra pashyat stithan partah. Tatra pashyat stithan partah. पितृनत पितामहान् पितृनत पितामहान् पितृनत पितामहान् तत्र पश्यत् स्थितान् पार्थः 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 पितृनत पितामहान् आचार्यान् मातुलान् भ्रातॄन् आचार्यान् मातुलान् भ्रातॄन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा पुत्रान् पौत्रान् सखींस्तथा पुत्रान् पौत्रान् सखींस्तथा आचार्यान् मातुलान् भ्रातॄन् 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 पुत्रान् पौत्रान् सखींस्तथा तत्र पश्यत् स्थितान् पार्थः पितृनत पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.